मधुरम मधु मधुरम द्राक्षा मधुरा सुधापि मधुरैव तस्य तदेव हि मधुरम यस्य मनो यत्र संलग्नम् मनो मधुकरो मेघो मध्यपो मत्कुणो मरुत् मा मधु मर्कटो मत्स्यो मकारा दश चञ्चलाः येन केन प्रकारेण यस्य कस्यापि देहिनः संतोषं जनयेत् प्राज्ञः तदेवेश्वर पूजनम् रामायणं महाकाव्यं महाभारतमेव च उभे च विश्वविख्याते संस्कृतस्य महानिधि दुर्जनप्रियवादीति नैतद्विश्वासकारणं मधुतिष्ठति जिह्वाग्रे हृदये तु हलाहलम् साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्।